Namaste devotees. Today it is Mangalwar of Siddhi Yoga. Siddhi means attainment, success or achievement. On this auspicious day, I am chanting a very powerful and rarely available Mother Goddess Jwalamukhi Mantra. By chanting this mantra today with devotion for complete 108 times each in the morning and evening, Ishta Siddhi will be obtained. That is, wishes will be fulfilled as soon as possible. Workplace success will be obtained and negativity will be destroyed. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Om Shri Jwalamukhiye Namaha. याचे पुनः पुनरिदं प्रणिपत्या मातर्ज्वालामुखी प्रणतवाञ्छितसिद्धिदे त्वाम्। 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 याचे पुनः पुनरिदं प्रणिपत्या मातर्ज्वालामुखी प्रणतवाञ्छितसिद्धिदे त्वाम्।